व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इतिहामुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इतिहामुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तत्रापि चतुर्थपादस्य व्याख्यानं चलति। अद्य वयम् एकस्य सकृच्च देवतान्तात्तादर्थे यत् देवात्तल इत्येतेषां सूत्राणां विचारं कुर्मः। तत्र एकस्य सकृच्च इत्यस्य व्याख्यानं पूर्वदिनेपि किञ्चित् जातमासीत्। अत्र पुनः अग्रे तत्रैव विचार्यते। एतस्मिन् विषये अत्र एकः प्रश्नः उत्थापितः आसीत् यत् यदा अत्र क्रियाग्रहणम् अनुवर्तते एकस्य कृच्च इति सूत्रे तर्हि एकः पाकः इत्यत्र अत्र सकृत् आदेशः कथं न भवति इति प्रश्नः जायते। यथा सकृत् इति भवितव्य। एतस्य विषये भाष्यकारः कथयति, पूर्वयोश्चापि योगयोः कस्मान्न भवति द्वौ पाकौ त्रयः पाकाः चत्वारः पाकाः पञ्चपाकाः दशपाकाः। अत्रापि करणीयमासीत्। तदा उच्यते अत्र वस्तुतः क्रियायाः गणना नास्ति, नैतत् क्रियागणनम्। किं तर्हि द्रव्यगणनमेतत्। अर्थात् एकः द्रव्यविशेषः पाकः अर्थात् पक्वः वर्तते। द्वौ पाकौ त्रयः पाक एवं रूपेण द्रव्यस्य गणनम् अत्र वर्तते। कथं द्रव्यस्य गणनं वर्तते? अत्र तु क्रियापदं प्रयुज्यते पाकः इति। यतोः पच धातोः यदा भावे घञ् क्रियते तदा पाकः क्रिया इति भवति। अतः अत्र क्रियायाः कथनस्य सत्त्वात् कथं भवान् कथयति यत् अत्र द्रव्यगणनमस्ति क्रियागणनं नास्ति। उच्यते कृतविहितो भावः द्रव्यवत् भवति। कृत अभिहितः यः भावः सः द्रव्यवत् भवति। अर्थात् द्रव्यवत् अत्र कार्यं करोति, अर्थात् द्रव्यमेव कथयति। तत्र क्रियाविशिष्टं द्रव्यं कथयति। पाकक्रियाविशिष्टं यद् द्रव्यं तत् कथयति इत्यर्थः। तो अत्रापि एकः पाकः द्वौ पाकौ त्रयः पाकाः चत्वारः पाकाः पञ्चपाकाः दशपाकाः इत्यादौ अत्र द्रव्यस्य गणना वर्तते। यापि तर्हि द्रव्यगणनात् न प्राप्नुयात्, अतः अत्र सकृत् भावः न भवति एकस्य शब्दस्य स्थाने।
सकृत भुक्त्वा सकृत भोक्तुम अत्र भवति। सकृत भुक्त्वा सकृत भोक्तुम अत्र भवति। अत्र द्रव्यगणना नास्ति, अभी तो अत्र क्रियायाः गणनं वर्तते, अतः अत्र भवति। एवं पूर्वयोश्चापि योगयोः द्विर्भुक्ता द्विर्भोक्तुम त्रिर्भुक्ता त्रिर्भोक्तुम पंचकृत्वा भुक्त्वा पंचकृत्वो भोक्तुम दशकृत्वो भुक्त्वा दशकृत्वो भोक्तुम अत्रापि द्रव्य गणना वर्तते। अत्रापि द्रव्य गणनात् न प्राप्नोति, अतः अत्र न भवति। द्विर्भुक्त्वा द्विर्भोक्तुम त्रिर्भुक्ता त्रिर्भोक्तुम इत्यादिषु सर्वेषु स्थलेषु अत्र क्रियायाः गणना नास्ति, अपितु द्रव्यस्य गणना वर्तते, अतः द्रव्यगणनात् अत्र न प्राप्नोति। यदि भाष्यकारः अत्र उत्तरं ददाति, एतद्विषये कैयटः किञ्चित् विचारयन् कथयति। यदा एकमेव पाक्यं दुष्पक्यं तदा एतत् उदाहरणं द्वौ पाकौ, अर्थात् सुवर्णस्य द्वौ पाकौ, सुवर्णस्य त्रयः पाकाः, सुवर्णस्य चत्वारः पाकाः, पञ्चपाकाः, दशपाकाः एव रूपेण तत्र कथितं वर्तते। तो एवं ही अभ्यावृत्तिर्भवति। तद्भेदाच्च अत्र पाक्यस्य भेदः भवति, पाक्यपदार्थस्य भेदः भवति। यदा तु पाक्यद्रव्यभेदात् पाकभेदः तदा अभ्यावृत्ति अभावात् पूर्वयोगाभ्यां प्रत्ययाप्रसंगः, प्रत्ययस्य अत्र अप्रसंगः भवति। अत्र पूर्वयोगः भवति। तो एकं सूत्रं वर्तते, एकस्य सकृच्च। इतः पूर्वं यत् सूत्रं वर्तते एकस्य सकृच्च इत्यस्मात् प्राक् तद् वर्तते द्वित्रिचतुर्भ्यः सुच्। यतो हि द्वित्रिचतुर्भ्यः सुच् इत्यपि सूत्रं द्विशब्दात् त्रिशब्दात् चतुर्शब्दात् एतेभ्यः संख्यावाचकेभ्यः क्रियाभाववृत्तिकरणे वर्तमानेभ्यः सुच् प्रत्ययः भवति। अत्रापि एतदपि सूत्रं तथैव करोति। एकः सकृच्च इत्यपि सूत्रं तथैव करोति। अतएव अत्र उक्तं पूर्वयोगाभ्यां प्रत्ययस्य अप्रसंगः। कथं? वाक्यद्रव्यभेदस्य कथनं वर्तते। वाक्यद्रव्यभेदात् एव पाकभेदः भवति, अतः अभ्यावृत्ति अत्र न वर्तते, क्रियाभ्यावृत्ति करणीया भवति। तत्रैव अत्र सकृत् भावः एकस्य स्थाने द्वित्रित्यत्र सुच् प्रत्ययः न भवति इत्यर्थः। नैतत् क्रिया गणनम् इति भाष्यग्रन्थः यः वर्तते तद्विषये अत्र वदति कैयटः। अभ्यावृत्तिग्रहणादेव क्रिया संप्रत्ययः सिद्धः। यदा अभ्यावृत्तेः गणनं भवति तदैव क्रिया ज्ञानं संभवति। न हि द्रव्यगुणयोः स्वभाव सिद्धयोः शब्देन प्रतिपाद्यमानो अभ्यावृत्ति संभवति। यतो हि स्वभाव सिद्धयोः द्रव्यगुणयोः शब्देन प्रतिपाद्यमानयोः अभ्यावृत्ति न संभवति। कथं? साध्यार्थ विषयत्वात् तस्याः साध्यार्थ विषयत्वात्, अर्थात क्रिया या भवति सा साध्यार्थ विषया भवति। तस्मात् क्रिया विशेष प्रतिपत्त्यर्थम अत्र क्रियाग्रहणं कृतं वर्तते। क्रियाभ्यावृत्तिगणने एवं रूपेण कथितं वर्तते। तेन साध्य स्वभावैव क्रिया गृह्यते। या क्रिया साध्य स्वभाव वर्तते सा एव क्रिया अत्र गृह्यते। पाकादिभिः शब्दैस्तु या क्रिया अत्र कथ्यते सा सिद्ध स्वभाव अभिधीयते। यतो हि सिद्धतायां क्रियायामेव घयादि प्रत्ययानां विधानं भवति। कारणं वर्तते तथा। यद्यपि धातुना अत्र साध्य स्वभाव क्रिया अभिधीयते, तथा प्रत्ययार्थस्य प्राधान्यात् अत्र साध्यत्वं गुणभूतम् अप्रधानभूतम् इति क्रियाग्रहणात् इह सिद्धता धर्म युक्त पाकाद्यग्रहः
सिद्धता धर्म युक्त पाकादेह ज्ञान भवति ग्रहणं भवति। अन्यत्र तु धातुवाच्य क्रियाश्रय पाकादिषु कार्यं भवति। अन्यत्र धातुवाच्य या क्रिया तदाश्रय पाकादिषु कार्यं भवति। यादृशी च पूर्वसूत्रे क्रिया गृहीता भवति तादृशेव क्रिया अत्रापि अनुवर्तते इति एकः पाकः इत्यत्रापि अयमेव परिहारः कथनीयः। यतो हि यथोक्तम् न्यायम् अप्रतिपद्य कृतः विहितः भावः द्रव्यवत् भवति इति सामान्येन यत् कथनं वर्तते तेन घयादीनाम् अव्यकृताम् विशेषम् अज्ञात्वैव अत्र अयं प्रश्नः जातः इहापि तर्हि द्रव्यगणनात् न प्राप्नोति इत्युक्तवान्। अत्र नागेशः अभ्यावृत्तिग्रहणादेव क्रिया संप्रत्ययः सिद्धः इति यत् कैयट् कथनं वर्तते तद्विषय कथयति। द्रव्यगुणयोः न गणना योग्यं पुनः पुनः जन्म। द्रव्यगुणयोः न गणनायोगं पुनः पुनः जन्म भवति यतः एकैव तेषाम् उत्पत्तिः। क्रियायाः तु धातुता निवृत्तभेदायाः एव प्रत्ययेन भवति पुनः पुनः उत्पन्ना इति प्रतीतिः। द्रव्यगुणयोः गणनायोग्यं पुनः पुनः जन्म न भवति यतः एकैव तेषाम् उत्पत्तिः। क्रियायास्तु धातुतः निवृत्तभेदायाः एव प्रत्ययेन पुनः पुनः उत्पन्ना अर्थात प्रतीति भवति आवृत्तिः भवति। द्रव्यस्य तु अनिवृत्तभेदस्यैव शब्देन उपादानात् द्रव्यस्य तु अनिवृत्तभेदस्य यस्य भेदः निवृत्तः नास्ति शब्देन उपादानात् गृह्णात् न पुनः पुनः उत्पत्तिः न च अभ्यावृत्तिः। अतः पुनः पुनः जन्मयोग्यस्य जन्मैव च अभ्यावृत्ति पदेन कथ्यते। अभिमुखी इत्यर्थक अभिपद स्वारस्यात् इति रूपेण नागेशः प्रतिपादयति। अग्रे तावत् भाष्यकारः एतद् विषये पुनः विचारेण कथयति। यदि खल्वः पुनः पुनः आवृत्तिः अभ्यावृत्तिः द्विरावृत्ते सकृत इति स्यात् त्रिरावृत्ते द्विः इति स्यात्। यदा पुनः पुनः अभ्यावृत्तिः अत्र द्विरावृत्त वर्तते द्विरावृत्ते सकृत इति प्रयोगः भवति त्रिरावृत्ते द्विः इति प्रयोगः भवति अर्थात् सुच इति भवति। आद्या हि क्रियावृत्ति अभ्यावृत्तिर्न भवति किं तर्हि अभिमुखी भवति। एतच्च अभिग्रहणात् ज्ञायते अन्यथा क्रियाभिवृत्ति गणनय इत्येव सूत्रं वदेत्। अग्रे तावत् उच्यते अभ्यावृत्ति पदार्थः कः इति धिया अत्र विचारः प्रस्तूयते भाष्यकारेण। भाष्यकारः कथयति यत् एवं तर्हि अनुवर्तते अभ्यावृत्ति ग्रहणम्। अत्र अभ्यावृत्ति ग्रहणम् अत्रापि अनुवर्तते एकः सकृत् इत्यपि सूत्रे न तु पुनः आवृत्ति अभ्यावृत्ति तस्य अभ्यावृत्तेः ग्रहणं पुनः पुनः आवृत्ति अभ्यावृत्ति इति तु न। कैयटः अत्रापि कथयति पूर्वा च परे प्रत्यभिमुखी परे च पूर्वां प्रत्यभिमुख्यौ इति विषय अत्र कथयति। एवं तर्हि अभ्यावृत्ति ग्रहणं न तु पुनः पुनः आवृत्ति अभिवृत्ति किं तर्हि अभिमुखी प्रवृत्ति अभ्यावृत्ति अभिमुखी या प्रवृत्ति स अभ्यावृत्ति कथते। पूर्वा च परे च प्रत्यभिमुखे परे च पूर्वां प्रति अभिमुख्यौ यस्य तात्पर्यं किमस्ति। अत्र कैयटः कथयति अस्ति हि तासां प्रवृत्तीनाम् एक साधनानां परस्परापेक्षा तासां प्रवृत्तीनाम् एक साधनायाम् एकस्मिन् साधने तो तेन किं भवति
तत्र अभिमुखी प्रवृत्ति अभ्यावृत्ति कथ्यते पूर्वाचा प्रवृत्ति ही पूर्वाचा परे च प्रत्यभिमुखी परे पूर्वाम प्रति तो पूर्वाचा परे प्रत्यभिमुखी और परे च पूर्वाम प्रत्यभिमुख्यौ एव रूपेण अत्र प्रतिपादितम् अर्थात तासां प्रवृत्तीनां एक साधारणं परस्परापेक्षा एतावत्याः एताः प्रवृत्तयः इत्युक्तं वर्तते सकृत् भुक्ते इत्यादौ ते एकस्या अपि वृत्तेः स्वरूपलाभं प्रात्यभिमुखम् अस्ति अतः सकृत् भुक्ते इत्युच्यते। अग्रे तत्र भाष्यकारः अत्र व्याख्याति यद्यपि उच्यते अनुवर्तमानेऽपि क्रियाग्रहणे हि कस्मान्न भवति एकः पाकः पूर्वयोश्चापि योगयोः द्वौ पाकौ त्रयः पाकाः चत्वारः पाकाः पंच पाकाः 10 पाकाः तो अत्र एकः पाको इत्यस्य एकस्य स्थाने सकृत् भावः द्वौ पाकौ इत्यत्र तत्र अभ्यावृत्ति विषये अत्र सुच प्रत्ययः कथं न भवति इति प्रश्नः उच्यते तस्य विषये पूर्वमेव विचारः सञ्जातः पुनः तत्र विचारस्य आवश्यकता नास्ति कः विचारः सञ्जातः उच्यते अत्र क्रियागणनं नास्ति द्रव्यस्य गणनं वर्तते नैतत् क्रियाग्रहणं किं तर्हि द्रव्यगणनम् एतत् कथं द्रव्यगणनं यतो यत् कृत् प्रत्ययः जातः कृत अभिहितः यः भावः स द्रव्यवत् भवति द्रव्यवत् प्रकाश्यते इति कथितमस्ति अत्र पुनः चर्चा क्रियते ननु चोक्तम् यहापि तर्हि द्रव्यग्रहणात् न प्राप्नोति सकृत् भूत्वा सकृत् भोक्तुम् पूर्वयोश्चापि योगयोः द्विर्भुक्ता द्विर्भुक्तम् त्रिर्भुक्ता त्रिर्भोक्तुम् पंच कृत्वा भुक्ता पंच कृत्वा भुक्तुम् 10 कृत्वा भुक्ता 10 कृत्वा भुक्तुम् अत्र कथं न प्राप्नुयात् उच्यते द्रव्य गणनात् न प्राप्नोति अत्र द्रव्यस्य गणना वर्तते न तु क्रियाया अतः अत्र न भवति उच्यते अयं दोषः नास्ति क्रियागणनात् भविष्यति क्रियागणनात् भवति कथं कृत अभिहितः भावः द्रव्यवत् अपि क्रियादपि क्रियावदपि यद्यपि अर्थात् तत्र अर्थद्वयं कथयति कृतभिहितः भावः द्रव्यवत् अपि प्रकाश्यते क्रियावदपि प्रकाश्यते तो यदा क्रियावदपि प्रकाश्यते तदा अत्र प्रत्ययः भवति इत्यर्थः इति तात्पर्यं भगवतः भाष्यकारस्य अत्र कैयटः एतस्य विषये सम्यक् विचारयति स कथयति द्रव्यवत् इति अत्र एतद् विषयवादः द्रव्यवत् प्रकाश्यते यद् द्रव्यवत् भवति कृतभिहितः भावः द्रव्यवत् भवति इति अयं विषयः यथा द्रव्यं लिंग संख्या साधनैः संबध्यते तथा घयाद्यभिहितोऽपि भावः लिंग संख्या साधनैः संबध्यते यतोहि लिंग संक्रियान्वित्वं कारकत्वं लिंग संख्या कारक से कारकात् एतैः तस्य संबंधः तथा भवेत् यथा द्रव्यं लिंग अत्र एवं उक्तमस्ति उच्यते नैष क्रियागणनात् भविष्यति कथं कृतभिहितः भावः द्रव्यवत् प्रकाशे क्रियादपि प्रकाश्यते इत्युक्तं वर्तते अग्रे तावत् कैयटः कथयति अव्ययकृतविहितस्तु भावः लिंग संख्या साधन संबंधः भावात् अव्यय रूपः यः कृत प्रत्ययः यथा तून प्रत्ययः त्वा प्रत्ययः एवं सुच प्रत्ययः सुच प्रत्ययः एते सर्वे प्रत्ययाः अव्ययसंज्ञकाः भवन्ति तो तत्र अव्ययकृतविहितः यः भावः तत्र लिंग संख्या कारकस्य संबंधत्वाभावात् साध्य स्वभावः प्रतीयते न तु सिद्ध स्वभावः अत्र अतः क्रियावदेव असौ न भवति द्रव्यमिति क्रियावदेव असौ भवति न द्रव्यवत् तत्र क्रियाभ्या वृत्ति सद्भावात् अत् प्रत्ययः भवति अभिप्रतिषेध विषयाख्यात वाच्य क्रियापेक्षस्य क्रियावत् इत्यतिदेशः तत्र अतिदेशः भवति पूर्व सूत्रे संख्या ग्रहणम् अनियत विशेषवाचि भूर्यादि निवृत्त्यर्थं वर्तते ते हि बहुगुण शब्दाभ्यां नियमार्थाभ्यां संख्या प्रदेशेषु निषिद्ध ग्रहणार्थात् तेषां गणनं भवति अत्र प्रश्नः भवति अभ्यावृत्ति इति पदं किमर्थम् अत्र दत्तमस्ति अभ्यावृत्ति ग्रहणं किमर्थम्
तदा उच्यते पंचपाकाः इत्यत्र क्रियामात्र गणने अत्र प्रवृत्तिः न स्यात् एतदर्थम् अत्र वर्तते। अभ्यावृत्ति ग्रहणे च क्रियमाणे क्रियाग्रहणात् क्रियायाः एव विशेषा क्रियते न अन्यथा। तदेदं यदा एकस्याः एव क्रियायाः जन्मलक्षणाः प्रवृत्तयः अत्र गण्यन्ते तदा कृतसुचादयः प्रवृत्तयः भवन्ति, अन्यथा न भवति इत्यर्थः। तो यदि तर्हि घयाद्यन्त प्रयोगे कृतसुचादयः प्रत्ययः न भवन्ति, अतः कथं द्विरावृत्तिः द्विः प्रयोगो द्विर्वचनम् इत्यादयः कथं करणीयः। द्विर्वचनैः इति ज्ञापकात् क्वचित् तत्र कथा विषये अत्र तत्र गणन ग्रहणं यत्र साक्षात् अभ्यावृत्ति गणनम तत्र प्रत्ययार्थम, अन्यथा क्रियाभ्यावृत्तौ इत्युच्यमाने सप्तदश प्राजापत्यान् अयान् तु परान् एकवर्णान् आलभेत इत्यत्रापि आलम्बन क्रियायाः आभिमुख्येन प्रवृत्ति संभात साधन भेद सामर्थ्य प्रतिपन्न भेदालंबन क्रियावृत्ति विषये। तो एवं रूपेण अत्र एतस्य विषये विचारः अत्र सञ्जातः। अग्रे तावत् सूत्रं वर्तते देवतान्तात् तादर्थे यत्। एतस्य सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् देवता शब्दान्तात् प्रातिपदिकात् चतुर्थी समर्थात् तादर्थे यत् प्रत्ययः भवति तदर्थ एव तदेव तादर्थे यत् प्रत्ययः भवति, अर्थात यत् प्रत्ययस्य विधानं जायते। तदर्थ इत्यस्य किं तादर्थेति शब्द तदर्थ एव तादर्थ्यम् आज चतुर्वर्ण्यादिष्वात् अत्र शय प्रत्ययः वर्तते। तो एवं रूपेण अत्र उच्यते देवता शब्दान्तात् प्रातिपदिकात् चतुर्थी समर्थात् तादर्थे यत् प्रत्ययः भवति तदर्थ एव तादर्थ्यम् अत्र वर्तते। चातुर्वर्ण्यादित्वात् अत्र शय प्रत्ययः अत्र भवति। तत् इत्यनेन प्रकृत्यर्थः निर्दिश्यते। यथा अग्निदेवतायै इदम् इति विग्रहे अग्निदेव शब्दात् देवता शब्दात् तत्र यत् प्रत्ययः भवति। एवं पितृदेवता इति पितृदेवत्यं भवति, वायुदेवत्यं भवति, अत्र सर्वत्र यत् प्रत्ययः। एवं रूपेण अत्र सूत्रमिदं काशिका ग्रन्थे व्याख्यातं वर्तते। अत्र भाष्यकारः किं प्रस्तौति कथं व्याख्याति एतत् सूत्रम् उच्यते। देवतान्तात् इत्युच्यते तत्र इदं न सिद्ध्यति, पितृदेवत्वम् अत्र न सिद्ध्यति। यतो देवतान्त शब्दः अत्र वर्तते, तत्र देवता अत्र एतत् सिद्धि न स्यात्। कथं न सिद्धि स्यात्? यतो हि पितरः भिन्नाः भवन्ति, देवताः भिन्नाः भवन्ति। न हि पितरो देवताः, पितरः देवताः न कथ्यन्ते। पितृजाति भिन्ना वर्तते, देवत्व जाति भिन्ना वर्तते। देव शब्दस्य जाति विशेषवाचित्वात् भिन्न जातीयाभिधानिना सामानाधिकरण्याभावात् अत्र तेषां ग्रहणं न भवितुमर्हति इति अत्र कैयटः कथयति। अत्र समासाभावात् प्रकृतिरेव नास्ति, अत्र प्रत्ययः कथं स्यात्? उच्यते क्रिया शब्दः देवता शब्दः न तु जातिवाची इत्यर्थः। अत्र देवता शब्दः क्रियावाची वर्तते, न तु अत्र द्रव्यवाची वर्तते। अतः अत्र दोषः भवति इति कैयटः व्याख्यातवान्। एतस्य विषये क्रिया शब्दः देवता शब्दः न तु जातिवाची इत्यर्थः इत्युक्तवान्। एतद्विषये अत्र उद्योतकारः कथयति यद् भवान् कथयति अत्र देवता शब्दः वर्तते, किन्तु पितॄणाम् अपि श्राद्धादौ देवतात्वम् अस्त्येव। यतो हि
यदुद्देशक द्रव्य त्यागः भवति स एव देवता भवति, उद्देशं द्रव्य देवता भवति इत्युक्तम् अत्र वर्तते। अत्रापि हविः दीयते, पिण्डदानादिकं क्रियते, तस्य उद्देश्यं पितरः भवन्ति इति कृत्वा तेऽपि देवताः इति कथनस्य आशयः। तदा तेन त्यज्यमान हविरुद्देश्यकम् देवात्तर इति सूत्रम्। एवं एतस्य विषये अत्र विचारः प्रस्तुतः भगवता भाष्यकारेण। अग्रे तावत् कथितम् अत्र दोषः नास्ति, नैष दोषः। कथं? दिवेरैश्वर्यकर्मणोः देवः तस्मात् स्वार्थे तल। दिवेः ऐश्वर्यकर्मणोः देवः, एवं अत्र विचारः भवति नैष दोषः। दिवेः ऐश्वर्यकर्मणः देवः, दिव धातुः यत् ऐश्वर्य अर्थः कर्म इति अर्थः तत् विषयकः अत्र देव शब्दः वर्तते। तस्मात् स्वार्थे अत्र तल वर्तते देव शब्दात्, तेन देवता इति शब्दः वर्तते। एवं च कृत्वा देवदेवता देवदेवत्यम् इत्यपि तत्र सिद्ध्यति। अर्थात जाति शब्द तथे देवता शब्द से द्वयोः पर्यायत्वात् युगपत प्रयोगः न भवेदिति कृत्वा तत्तत्वं वर्तते। इत्थम् एतत्सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे यत् सूत्रं वर्तते देवात्तल, तो देवात्तल इति सूत्र विषये अत्र कथयति काशिकाकारः यत् तादर्थे इति निवृत्तम्। अत्र तादर्थे इत्यस्य सम्बन्धः न भवति। तेन देव शब्दात् स्वार्थे तल प्रत्ययः वर्तते। देवः एव देवता, अनेन देवता शब्दस्य पूर्णस्य कथनं जायते इति अत्र सूचितम्। देव एव देवता। अत्र यह तल प्रत्ययान्ता भवति तत्र अग्रे तावत् उच्यते तलि स्त्री लिंग वचनम। यत्र तल प्रत्ययः भवति तत्र स्त्रीलिंगता उच्यते। तल स्त्रीलिंगं वक्तव्यं, देवता इत्येव भवति। तत्र प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति अत्र यत् स्त्रीलिंग वचनं करणीयं भवति। उच्यते देव शब्दः पुल्लिंगः भवति। अयं तल प्रत्ययः स्वार्थिकः वर्तते। तो ये स्वार्थिकाः प्रत्यया भवन्ति ते प्रकृततः लिंग वचनानि अनुवर्तन्ते। स्वार्थिकाः प्रत्ययाः, स्वार्थिकः यः शब्दः भवति सः अत्र प्रकृतेः एव लिंग वचनम् आश्रयति। तो देव शब्दायं पुल्लिंगः, स्वार्थिकश्च अयं प्रत्ययः। तो स्वार्थिकाश्च तस्य सत्वात् एवं एतस्य विषये विचारः भवति। उक्तं वा किमुक्तं? स्वार्थिकाः तिवर्तन्ते लिंगवचनानि। स्वार्थिका प्रत्ययः लिंगवचनस्य अतिक्रमणं कुर्वन्ति। अतएव अत्र देव शब्दः तल प्रत्यय कृते सति अत्र स्त्रीत्वं प्राप्नोति। तो इत्थम् एतस्यापि सूत्रस्य व्याख्यानं संपद्यते। अत्रैव विरम्यते च। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।